सरसरसे नमहाध्ने त्वं राजानभ्यो अस्मानस्तः कर्तुर्गानविश्वाः गोस्तप्रत्येवदानदुर्देववादोताकरवादिशन्योः विश्वान्नोदुर्गहजातवेदासंवृन्दनामकरितादिवर्षे अग्नेयत्यवन्मनसागणानोऽस्माकं भोज्यविधातनोनाजितं सहमानबुद्धमग्निकं भुवेव परमदस्ताः सनः परशादिगरुघ्राणविश्वाक्षामदेशोदुर्गातग्निः तत्तो शीतमिच्छत्तरे शोकानभोकानन्दुभस्ये स्वाकाभ्ये अनुवं प्रकृजस्वासभ्यं चासो कथमाविजस्वः गोविजस्तमेशो शक्तं कवेन्द्रविष्णोरसञ्चरेवनाकस्तपुष्टोभितं वसानोः वैष्णवीं लोके हेमाव्यन्तं कात्यायनाय विद्महे कन्याकुमारधीमहि तन्नो दुर्गे प्रचोदयात् कुचिं तेषां विद्महे सप्तनाथाय धीमहि सुब्रह्मण्यस्वामिः प्रचोदयात् तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् कात्यायनाय विद्महे कन्याकुमारधीमहि तन्नो दुर्गे प्रचोदयात् सुब्रह्मण्यस्वामी दिवसा मानवः क्षीराभिषेकस्थानं समर्पयामि। ओम तच्चैहोदामहे मातुं विघ्नाया नाथुं विघ्नपदहे दैवेहं स्वस्तिरस्तुनः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्चिकामदेशसम्बन्धास्तद्विपदेः चन्द्रपुष्पदेः ओम शान्तिः सहस्रशीर्षः पुरुषः सहस्राक्षसहस्रपाद सभोगं विश्वतो स्वाहा रक्तकृष्टहर्षः कुलं पुरुष एकेकं सर्वं यद्भूतं यच्च बुद्ध्यं तावतत्त्वसेवानः इदं तेनाभिरोगीयतास्वनिमामतोऽध्यायामेषपुरुषः अभोस्य विश्वाभूतानि पादशावतन्तिविद्वारोहत्तयत्पुरुषः आगोस्येनात्मात्मनहरो विश्वं यत्राहत् नाशनाशने अभितस्माहद्विराजचालितविराजो अधिपुरुषः प्रजातोऽत्यारिकरः तस्याद्भुविमतोत्परः यत्पुरुषेण हर्षः हेमाचक्रवसन्तो वर्षतीनाचं विश्वनिर्भशर्कविः सप्ताश्च संवरेणः यस्सत्तसत्तः एवानिर्गन्तर्गानाः अत्यन्तविषम्पशन् सम्यग्गन्तरिषमोक्षन्मनुषं जातः एतदेवायतन्तः सत्या पश्येष्टविशे तस्मान्नाः सर्वतः सम्भवं पशूनं पादं देवायज्ञान आदिज्ञानभागास्ते तस्मान्नाः सर्वतः इदस्सामानसिद्धिरेः सन्धानं संसिद्धिरे तस्मात् इदस्तस्मात् जातः तस्मादश्वाजानिन्दः येकेशोपजातः आमोहविद्महे तस्माच्छाताचार्यः यत्पुरुषं जातमुपकृताभिकल्पयन् उदङ्किमस्य गोवाहुकाभूतो वाजाश्चेते रामणोः सुमतमासिद्धाहोराजन्धकृताः ऊरो ततस्सद्वैकहमस्तां शुभ्रो अजागतः चन्द्रमानसो जातः चक्षोषोभ्यो भजागतमुदातिन्द्रस्ताद्विश्चः प्राणद्वयजातः नाभ्याससन्तरिक्षं विष्णोदोषमस्कृतः पद्माभूषितस्तोत्राः यथारोताकन्नकल्पयन् वेदाहरेदं वरुषं महन्तं नायद्वर्णं तमसुपाले सर्वाणि रूपाणि विचित्ररेखानामानि पुष्पाणि पदनिस्तास्ते तापापरश्चाद्धवताजहाराजप्रतिघ्नान् प्रतिशस्यशस्सहमेवं विद्धानामधिकबोधीनान्यः पञ्चायनायुधते यज्ञेन यज्ञवैजन्तदेवाः नागर्भाणि शतमान्यासन्ते हनाकं महिमार्चतन्ते यत्कपूर्वे साध्या सन्ति देवाः ब्रह्मण्यस्वामित्वात्मनः सर्वोपचारिकः श्मरोपसादं समर्पयामि।